मुदाकरत्तमोदकं सदा विमुक्तिसाधकं कलाधरावदंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितात्कभास्वरं नमत्सुरारिनिर्जरं नतातिकापदुद्धरं सुरेश्वरं यतीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेधरोदरं वरं वरेव वक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोर्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवर्षणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिम् अन्तकान्तकात्मजं त्वचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमद्भुतं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्महं प्रजल्पति प्रवादहे हृदि स्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां क्षमाहितायुरष्टबोधिमभ्युवैति सोचिरात्।